ॐ श्री श्रीमहागणाधिपते नमः ॐ श्री गुरुभ्यो नमः हरिः ओम् श्रीदत्तात्रेयशरणस्तोत्रं दत्तात्रेय तव शरणं दत्तानाथ तव शरणं त्रिगुणात्मक त्रिगुणातीत त्रिभुवनपालक तव शरणं शाश्वतमूर्ते तव शरणं श्यामसुन्दरा तव शरणं शेषाभरण शेषभूषण गुरु तव शरणं षड्भुजमूर्ते तव शरणं षड्भुजयति वर तव शरणं दण्डकमण्डलगदापद्मा शङ्खचक्रधर तव शरणम् करुणानिधे तव शरणं करुणासागर तव शरणं श्रीपाद श्रीवल्लभ सरस्वती तव शरणं श्रीगुरुनाथ तव शरणं सद्गुरुनाथ तव शरणं कृष्णासङ्गमतरुतलवासी भक्तवत्सला तव शरणं कृपामूर्ते तव शरणं कृपासागर तव शरणं कृपाकटाक्षकृपावलोकन कृपानिधे प्रभु तव शरणं तव शरणं पूर्णानन्दा पूर्णपरेसा पुराणपुरुषा तव शरणं जगदीसा तव शरणं जगन्नाथ तव शरणं जगत्पालकजगदादीसा जगदोद्धार तव शरणम् अखिलान्तरा तव शरणम् अखिलैश्वर्या तव शरणं भक्तप्रिया वज्रपञ्जरा प्रसन्नवक्त्रा तव शरणं दिगम्बरा तव शरणं दीनदयाघन तव शरणं दीननाथ दीनदयाला दीनोद्धारा तव शरणं तपोमोर्ते तव शरणं तेजोरासी तव शरणं ब्रह्मानन्दा ब्रह्मसनातन ब्रह्ममोचना तव शरणं विस्वात्मका तव शरणं विश्वरक्षका तव शरणं विश्वम्भरा विश्वजीवन विश्वपरात्परतवसरणं विज्ञान्तकतवसरणम् विज्ञनासना तव शरणं प्रणवातीता प्रेमवर्धना प्रकाशमूर्ते तव शरणं निजानन्दा तव शरणं निजपददायक तव शरणं नित्यनिरञ्जननिराकार निराधारा, निराधारा तव शरणं चिद्घनमूर्ते तव शरणं चिदाकार तव शरणं चिदात्मरूप चिदानन्द चित्सुकन्द तव शरणम् अनादिमूर्ते तव शरणम् अखिलवतार तव शरणम् अनन्तकोटिब्रह्माण्डनायक अघटितघटना तव शरणं भक्तोद्धार तव शरणम् भक्तरक्षका तव शरणं भक्तानुग्रुरुभक्तप्रिय पतितोद्धार तव शरणं नमः शिवायै च शिवाय नमो नारायणाय